माम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। वह प्रापणे अयं धातुः यजादिषु पठितं वर्तते। भादिगणः तत्र कश्चन अन्तर्गणः वर्तते, यजादि यजादयः, तत्र पठितं वर्तते अयं धातुः। पश्यतु धातुपाठे वह प्रापणे यजादयः अनुदात्ताः स्वरितेतः। वह प्रापणे अनुदात्तः स्वरितेत। अयं इदं चिह्नं स्वरितचिह्नं, दण्डः। एवं क्रियते चेत् अनुदात्तः, अनुदात्तम्। उदात्तस्य चिह्नं नास्ति। वह प्रापणे, प्रापणं नाम किं? प्राप्तिः। प्राप्तिः नाम लब्धिः अपि। यथा आङ्ग्लभाषायां रीचिङ्ग् इति कथ्यते, तदपि प्राप्तिरेव। स्थानं प्राप्तम् इति कथ्यते। गमनेनापि प्राप्तिः भवति, तस्मात् गतिः इत्यपि प्राप्तिरेव उच्यते कदाचित्। गत्वा एकं स्थानं प्राप्यते, अथवा अन्येन केनचित् कर्मणः फलरूपं किञ्चित् प्राप्येत। कर्मणः फलं प्राप्यते, गमनम् अपि कर्म, तस्यैव फलं, तस्यापि फलं प्राप्यते। यदा कञ्चित् देशं प्राप्नुयामः तदा गमनरूपस्य कर्मणः फलम् अस्माभिः प्राप्तम् इति प्राप्तं, देशः प्राप्तः, देशः गतः एवमुच्यते। प्राप्तः इत्यर्थे गतः इत्यपि प्रयुज्यते कदाचित्। वह प्रापणे, तस्मात् कदाचित् वह धातुः गत्यर्थेपि प्रयुज्येत। वहति। यथा वहति नदी, वहति नाम स्रवति इत्यर्थः। भारं वहति तत्र निजर्थः वर्तते। भारं वहति नाम तत्र प्रापयति इत्यर्थः। तत्र नयति इति, वहति प्रापयति इत्यर्थे प्रयुज्यते। अस्य नयनार्थे प्रायः वह धातुः आधिक्येन प्रयुज्यते। तत्र प्रापणं नाम प्रापणिच्। प्रापयति नाम किम्? अन्यं प्रापयति इत्यर्थः। प्रेरणार्थः वर्तते तत्र प्रेरणार्थः वर्तते। स्वयं प्राप्नोति इति न, अन्यं प्रापयति इत्यर्थः। भारं वहति नाम भारम् एकस्मिन् स्थानं प्रापयति इत्यर्थः।
नीत्वा एकस्मिन् स्थानं प्रापयति। एकस्मिन् स्थानं प्रापयति। स्थानं किं प्राप्नोति नाम भारः प्राप्नोति। अवगतं खलु? एषः स्थानं प्राप्नोति वा न वा इति न विवक्षितं, किन्तु भारः स्थानं प्राप्नोति, एषः प्रापयति। तदेव प्रायः वहनस्य अर्थः। यथा कश्चित् भारं वहति नाम भारम् एकस्मिन् स्थानं प्रापयति इत्यर्थः। तस्मात् प्रापणं नाम अत्र निजर्थः वर्तते, प्रापयति इत्यर्थः। प्रापयति इत्यर्थे वहति इति प्रायः प्रयुज्यते। रामं वहति इत्यादि प्रयोगाः वर्तन्ते। तस्मिन् अर्थे अयं धातुः द्विकर्मकः भवति। अजां ग्रामं वहति, एकं कर्म एकस्मिन् स्थानं प्रापयति। एकस्य कर्मणः एकं स्थानं प्रति प्रापणं वहनशब्दस्य अर्थः। तदा द्विकर्मकत्वं स्यात्। अजां ग्रामं वहति, अजां ग्रामं प्रापयति। तत्र ग्रामः अपि प्राप्तिक्रियायाः कर्म भवति ग्रामः। तस्मात् ग्रामं वहति। किं वहति? किं प्रापयति नाम अजां प्रापयति। एवं वह धातुः प्रायः द्विकर्मकः प्रयुज्यते। किन्तु कदाचित् नदी वहति, तत्र प्रापणार्थः नास्ति, तत्र गमनार्थः एव वर्तते। नदी वहति इति चेत् तत्र द्विकर्मको न भवति, तत्र अकर्मकत्वं स्यात्। नदी वहति नाम प्रवहति इत्यर्थः। कदाचित् सकर्मकत्वमपि स्यात्। नदी कञ्चित् देशं वहति नाम देशं प्रति वहति इति कदाचित् प्रयोगः स्यात्। तत्र द्विकर्मकत्वं नास्ति। अनेकार्थत्वं वर्तते। एकः धातुः एकस्मिन्नेव अर्थे प्रयुज्यते इति नियमः नास्ति। अनेकार्थता स्यात् धातूनां। कदाचित् कस्मिंश्चिदर्थे अयं धातुः विकर्मकः स्यात्। वचिस्वपि यजारीणां किति लिट्यभ्यासस्योभयेषाम् इत्येते सूत्रे अस्मिन्नपि धातौ प्रवर्तेते। लट् लकारः वह प्रापणे लट् वहति स्वरितेत्वात् अस्य उभयपदीत्वं वर्तते। तस्मात् वहति वहते वहति वहते वहते वहति वहतः वहन्ति वहसि वहथः वहथ वहामि वहावह वहामः वहते वहेते वहन्ते वहसे वहेथे वहध्वे वहे वहावहे वहामहे। एवं वह लिट् अस्य लिटि किं स्यात्? लिटि इट् भवेद्वा न वा? धातुः अनुदात्तस्वरः, तस्मात् अन्यत्र इट् न भवेत्, एका च उपदेशेऽनुदात्तात्। किन्तु लिटि क्रादिनियमात् इट् स्यात्। क्रादिषु न पठितं, तस्मात् इट् भवेत्। थलि किं भवेत्? थलि विकल्पेन इट् भवेत्। अचस्तास्वत्थल्य उपदेशे अत्वतः
इति पाणिन्यनुसारेण इट् न भवेत्, किन्तु भारद्वाजनियमात् इट् भवेत्। तस्मात् विकल्पः स्यात् थलि। लिटः स्थाने अधुना परस्मैपदे दृश्यते। लिटः स्थाने नल्, अस्य आदौ संप्रसारणं भवेद्वा न वा? आदौ संप्रसारणं भवेद्वा? वचिस्वपि यजादीनां किति इति संप्रसारणं न भवेत्। नाम अयं न कित्, अत्र कित्वं नास्ति। तस्मात् वचिस्वपि यजादीनाम् इति अस्मिन् न भवेत्। तस्मात् संप्रसारणं नास्ति चेत् द्वित्वं भवेत्, आदावेव द्वित्वं भवेत्। यदि संप्रसारणम् अत्रैव भवति तदा संप्रसारणं आदौ करणीयं, पूर्वं करणीयं। संप्रसारणं तदाश्रयञ्च कार्यं बलवत् इति परिभाषा वर्तते। तस्मात् यदि संप्रसारणम् अत्रैव भवति तर्हि संप्रसारणं करणीयं प्रथमतः, द्वित्वादपि पूर्वं। वह अधुना अभ्यासः वर्तते। लिट्यभ्यासस्योभयेषाम् इति संप्रसारणं भवेत्। लिट्यभ्यासस्योभयेषाम् इति संप्रसारणम् उ अ ह वह अ एवं स्यात्। अत्र संप्रसारणाच्च इति पूर्वरूपस्य एकादेशः उः वह अ इति भवेत्। हलादिशेषः उ वह अ। अधुना उपधात् वृद्धिः अत उपधायाः अस्य नित्वात् उपधा वृद्धिर्भवेत्। अत उपधायाः इति उपधा वृद्धिर्भवेत्। उ वाह अ उवाह उ वह अ उवाह। अतुस्, अतुस् इत्यस्य न उ इति नास्ति। वह अतुस्, अस्य कित्वं वर्तते। असंयोगा लिट् कित् इति अतुस् इति प्रत्ययः कित् भवेत्। कित्वात् वचिस्वपि यजादीनां किति इति संप्रसारणं भवेत्। उ अह अतुस्, उ अह अतुस्। पूर्वरूपम् उ उह अतुस्। अधुना द्वित्वं भवेत्। संप्रसारणादूर्ध्वं द्वित्वं भवेत्। पूर्वमपि तथैव कृतं यजधातावपि। लिटिधातोरनभ्यासस्य इति उह उह अतुस्। हलादिशेषः उ उह अतुस्। सवर्णदीर्घः उकारः उकारः द्वयोः सवर्णदीर्घः भवेत्। अकस्सवर्णे दीर्घः इति
ऊह अतुस् ऊहतुस् ससजुषोरुः खरवसाने विसर्जनीयः इति ऋत्वविसर्गौ ऊहतुः उवाह ऊहतुः ऊहुः एवमेव ऊहुः इति पुरुषे वह थल् अत्र पित्वं वर्तते थल् इत्यस्यापि पित्वं भवति सिप् सिपः पित्वात् थल् इत्यस्यापि पित्वं भवति स्थानिवदादेशो नल्विधौ इति तस्मात् अत्रापि वचिस्वपि यजादीनां किति इति सम्प्रसारणं न भवेत् तस्मात् द्वित्वं वह थ उ अह न अधुना सम्प्रसारणं लिट्यभ्यासस्योभयेषाम् इति सम्प्रसारणम् उ अह वह थ सम्प्रसारणाच्च उह वह थ हलादिशेषः उह न उ वह थ उवह थ अत्र पक्षद्वयं स्यात् पाणिनिमतेन सेट् भारद्वाजमतेन ऋतो भारद्वाजस्य अत्र ऋदन्तत्वं नास्ति तस्मात् इट् भवेत् पाणिनिमतेन अनिट् सेट् पक्षः दृश्यते सेट् चेत् उ वहिथ उवहिथ इति भवेत् उवहिथ किं भवेदिति द्रष्टव्यम् उ वह थ इत्यस्ति झल् किं भवेत् होढः हकारस्य ढकारादेशो भवेत् उवह ढ इति ढकारादेशो भवेत् न अत्र न एवं न वढ अत्र ढकारादेशः उवढ थ अयं झष् वर्णः झषस्तथो तथोर्धोधः इति सूत्रं वर्तते झषः परयोः तकार थकारयोः धकारादेशो भवति झषस्तथोर्धोधः एवं सूत्रं भवति झष्वर्णाद् उपरि वर्तमानस्य थकारस्य धकारादेशो भवति तस्मात् उ वढ ध ध अधुना ष्टुत्वं भवेत् ष्टुनाष्टुः इति ष्टुत्वं भवेत् न पठितं ओहो हो अस्माभिः न पठितम् अस्तु अस्तु पठ्यते अधुना वढ थ इत्यस्ति अत्र किञ्चित् अन्यत् सूत्रं प्रवर्तते
झषः तथोः धः अधः। झषः इति पंचम्यन्तं, तथोः षष्ठी द्विवचनं, धः इति प्रथमा। धकारादुपरि वर्तमानः अकारः उच्चारणार्थः, तत्र धकारः एव विवक्षितः। अधः इति षष्ठ्यन्तं, न धाः अधाः इति भवति। अधा इति शब्दः, तस्य प्रथमा एकवचनम् अधाः इति, किन्तु पंचम्यन्तः न षष्ठ्यन्तं भवेत् चेत् अधः इति भवेत्। यथा विश्वपः इत्यस्ति, आकारान्तः अधा शब्दः, षष्ठ्यन्तं षष्ठी एकवचनम् अधः इति भवेत्, विश्वपा शब्दवत्, आकारान्त पुल्लिंग शब्दः। अधः इति तस्य अधः षष्ठ्यन्तं। धा इति धातुः, लुधान्य धारण पोषणयोः इति धातुः, तस्य धकारस्य लुधान्य धातोः यः धकारः वर्तते तस्य अधः इति क्षम्यन्तम्। धकारादुपरि यः तकारः वा थकारः वा स्यात् तदा न भवेत्। अत्र तकारः वा थकारः वा नास्ति धा धातौ, किन्तु धा धातोः उपरि, धा धातोः परः यः थकारः वा तकारः वा थकारः वा स्यात् तदा तस्य धकारादेशः न स्यात्। किन्तु अन्यस्मात् झषः, अन्यस्मात् झषः धाधात्ववयव भिन्नस्य धाधात्ववयव भिन्नाझषः परः यः तकारः वा थकारः वा वर्तते तदा तस्य धकारादेशो भवेत्। झषः परयोः तथोः नाम तकार थकारयोः इत्यर्थः। अत्र तकारादुपरि वर्तमानः अकारः उच्चारणार्थः। तकार थकारयोः तकार थकारयोः स्थाने धकारः आदेशः अधः। अधः नाम धकारात् धा धातोः परस्य तकार परयोः थकार थकारयोः अयम् आदेशः न भवति। झषस्तथोर्ध्वोऽधः झषः परयोः तथोः धः स्यात् न तु दधातेः। दधातेः इति ष्टिप् निर्देशः। धा धातु ष्टिप् प्रत्ययः, धातु निर्देशे ष्टिप् प्रत्ययः। दधातेः नाम धा धातोः इत्यर्थः। धा धातोः परस्य तकारस्य वा थकारस्य वा धकारादेशः न भवेत्। धा धात्ववयवस्य
न धाधात्ववयव अवयवभूतात् झषः परस्य तकारस्य वा थकारस्य वा धकारादेशः न भवति। अन्यस्मात् झषः तकारस्य थकारस्य वा धकारादेशो भवति इत्यर्थः। झषः परयोः तथोः नाम तकारथकारयोः धः स्यात् धकारादेशः स्यात् न तु दधातेः दधातेः इति पंचम्यन्तं न तु षष्ठ्यन्तं। झषः परयोस्तथोर्धः स्यान्न तु दधातेः झषः परयोस्तथोर्धः स्यान्न तु दधातेः। अस्तु उ वह न वढ इति अभूत्। उवढ थ इत्यस्ति थकारस्य स्थाने धकारादेशः। नंबर 8 to 40. वढ ध ध अधुना ष्टुत्वं ष्टुनाष्टुः ष्टुनाष्टुः इति ष्टुत्वं भवति। वढ ढ धकारस्य ष्टुः वर्णः ष्टुवर्णः ढकारः स्थानेन्तरतमः इति। स्थाने प्रत्यासन्नः धकारस्य स्थाने प्रत्यासन्नः वर्णः स्थानकृतं प्रयत्नकृतं च आन्तर्यं वर्तते ढकारेण। अत्र स्थानकृतम् इति वक्तुं न शक्यते, प्रयत्नकृतम् आन्तर्यम्। बाह्यप्रयत्नकृतम् आन्तर्यं भवति अत्र। अधुना किं स्यात्? ढोढे लोपः। सूत्रं दृष्टं खलु? ढोढे लोपः ढकारस्य न दृष्टं ढोढे लोपः इति सूत्रं वर्तते। ढः ढे सप्तम्यन्तं लोपः ढोढे लोपः। सूत्रं तु सरलं। ढकारस्य लोपः भवेत् ढे परे ढकारे परे। ढकारस्य ढकारे परे लोपः स्यात्। ढोढे लोपः तस्य अर्थो न निर्दिष्टः सूत्रस्य अतिसरलत्वात्।
वढ् ढ इत्यस्ति। अधुना उ व ढ प्रथमढकारस्य लोपः अभूत्, ढोढे लोपः इति। अधुना किं प्राप्तम्? अधुना किं प्राप्तम्? ढलोपे पूर्वस्य दीर्घोणः इति सूत्रम् अस्माभिः पूर्वं कदाचित् पठितं। कदा इति न स्मर्यते मया, भवद्भिः वक्तव्यं। रोरि इति सूत्रं दृष्टं। रकार रेफस्य रेफे परे लोपः, तदा तदापि इदं सूत्रं प्रवर्तते। ढलोपे पूर्वस्य दीर्घोणः, ढकारस्य रेफस्य वा लोपः वर्तते चेत् तस्मात् पूर्वस्य अणः स्थाने दीर्घादेशो भवति इति सूत्रम्। ढलोपे पूर्वस्य दीर्घोणः, अत्र ढकारस्य लोपः वर्तते। दृढः इति तत्तु न, दृढः इति तु प्रतिलोमदृष्टान्तः, विपरीतदृष्टान्तः, प्रत्युदाहरणं। हरिरम्यः शम्भुराजते इति दृष्टान्तः, इत्युदाहरणं। दृढः तृढः इति प्रत्युदाहरणम्। अणः किम् इत्यस्य तत्र दीर्घः अणः इत्यस्ति। तत्र अण् इति किमर्थं निर्दिष्टम् इति चेत् तृढः इति प्रत्युदाहरणं। तत्र तृ इत्यत्र अण् नास्ति, अ इ उ नास्ति, ऋवर्णः वर्तते। ऋवर्णस्य दीर्घः न भवेत् इत्येतस्मात् हेतोः अणः इत्युक्तं। दीर्घः अणः इति स्थानिनिर्देशः वर्तते। अत्र अण् एव वर्तते। अत्र पूर्वः अण् वर्तते, ढलोपः ढकारस्य लोपोऽपि वर्तते, तस्मात् दीर्घः भवेत् इति। दीर्घः प्राप्तः। प्राप्तः नाम भवतीति नास्ति, प्राप्तः। किन्तु यदि प्राप्तस्य अपवादः वर्तते चेत् अयं प्राप्तः दीर्घः न भवेत्। अस्य अपवादः कश्चित् वर्तते वा न वा इत्यस्माभिः द्रष्टव्यं भवति। अस्य कश्चन अपवादः वर्तते। अपवादः सहिवहो रोदवर्णस्य इति। ओत् अवर्णस्य सहिवहोः ओत् अवर्णस्य इति। नंबर 112। ढलोपे इत्यनुवर्तते। ढलोपे दीर्घः इति न अपेक्षितः। दीर्घः इति न अपेक्षितम्। ओत् इत्यस्ति। अणः इति स्यात्। अवर्णस्य स्थाने ओत् आदेशः। ओत् नाम ओकारः। आदेशः कदा भवति?
ढलोपे ढलोपे इत्यत्र ढलोपः इत्येव अंशः अपेक्षितः। तत्र रेफस्य रलोपः इत्यंशः, ढलोपः नाम ढलोपः रलोपश्च, ढकाररेफयोः लोपौ विवक्षितौ। किन्तु अत्र रेफस्य लोपः तस्य प्रयोजनं नास्ति। सहिवहोः अकारयोः परस्तात् रेफलोपः न भवेत्, तस्मात् ढलोपे परे इत्येव अपेक्षितम्। सहि इति शहमर्षणे इति धातुः, शहमर्षणे धातुः, सहते इति, सहते तदेव तत्र तुमुन्नन्तः वर्तते चेत् सोढुम् इति भवति। अनेनैव सूत्रेण भवति तत् सोढुं, सोढव्यं, सोढः, सोढा पश्यतु पुस्तकं। सहि वहोरोदवर्णस्य अनयोः अवर्णस्य ओत्स्यात् ढलोपे स्यात् ढलोपे स्यात् ढलोपे इति संधिः। तत्र दकारस्य डकारादेशो भवति, ष्टुनाष्टुः इति, तस्मात् स्याड्ढलोपे इत्यस्ति। स्याद् ढलोपे अनयोः सहिवहोः अवर्णस्य स्थाने ओत् स्यात् ढलोपे, ढलोपे परे। अयं ढलोपे पूर्वस्य दीर्घोणः इत्यस्य अपवादः। उ व ढ इत्यस्ति चेत् दीर्घः प्राप्तः, किन्तु तस्य अपवादत्वेन सहिवहो रोदवर्णस्य, अत्र वह वर्तते, वह धातुर्वर्तते, अयम् अकारः वह धातोः अकारः, सहिवहोः इत्यस्ति, सह धातोः वह धातोः उभयोरपि यः अवर्णः वर्तते तदा ओकारादेशो भवेत्। अयं वकारः, अत्र वकारादुपरि वर्तमानः अकारः, अकारः वह धातोः अकारः, वह धातोः अवर्णः, अवर्णः इत्यस्ति, अकारः इति नास्ति, अवर्णः, तस्मात् दीर्घादपि भवति। यदि अकारः इत्युक्तः तर्हि ह्रस्वस्य एव अकारस्य भवेत्, किन्तु अत्र अवर्णस्य इत्यस्ति, तस्मात् दीर्घस्यापि भवेत्। यदि कदाचित् वह धातोः अकारः दीर्घः लभ्यते तदापि अस्य ओकारादेशः भवेत् ढलोपे सति। सहिवहो रोदवर्णस्य उ वो इति भवेत्, न वकारस्य ओकारादेशः न भवति, वकारादुपरि अकारस्य एव भवेत्। उवोढ उवोढ इति भवेत्, उवहिथ उवोढ इति।
अथुस् उवहथुः उवाह उवाह ऊहतुः ऊहुः उवहिथ उवोढ ऊहथुः ऊह उवाह उवह तत्र नित्वविकल्पः तस्मात् तत्र वृद्धेः विकल्पेन वृद्धिः स्यात् तस्मात् उत्तमपुरुषे रूपद्वयं स्यात् एकवचने उवाह उवह ऊहिव ऊहिम एवं परस्मैपदेषु आत्मनेपदेषु किं स्यात् तत्र सर्वत्रापि अभ्यास द्वित्वात् पूर्वमेव संप्रसारणं भवेत् आत्मनेपदेषु तस्मात् ऊहे ऊहाते ऊहिरे ऊहिषे ऊहाथे ऊहिढ्वेव ऊहिध्वेव इन् मध्ये वर्तते वा वर्तते ऊहिढ्वे ऊहिढ्वे ऊहिध्वे रूपद्वयम् अपि स्यात् नाम तत्र इकारः वर्तते इट् वर्तते इणः परः यः इट् तस्मादूर्ध्वं यः शीध्वं लुङ्लिटां धकारः वर्तते तस्य विकल्पेन भवेत् विभाषेटोः इति सूत्रं वर्तते विभाषेटः इति तत्र ऊहिध्वे ऊहिढ्वे इति उभे रूपे भवतः ऊहे ऊहिवहे ऊहिमहे इति उत्तमपुरुषः लुट् लकारः एतत् सर्वं भवद्भिः कर्तुं शक्यते इति मन्ये किञ्चित् पश्यामः लुट् लकारः वह ता अनिट् वह ता तत्र झषस्तथोर्धोधः इति आदौ हकारस्य ढकारादेशः वढ ता इति भवेत् झषस्तथोर्धोधः इति तकारस्य तास् इत्यस्य तकारस्य धकारादेशो भवेत् तस्मात् वढ धा इति भवेत् परं ष्टुनाष्टुः इति ढकारादेशो भवेत् वढ ढा इति भवेत् तदा ढलोपे ढोढे लोपः इति प्रथमस्य ढकारस्य लोपः व ढा इति भवेत् सहि वहो रोदवर्णस्य इति वोढा इति भवेत् वोढा वोढारौ वोढारः वोढासि वोढास्थः वोढास्थ वोढास्मि वोढास्वः वोढास्मः आत्मनेपदेषु वोढासे वोढासाथे वोढाध्वे एवं रूपाणि स्युः लृट् लकारे वह स्य ति इत्यस्ति वह स्य ति तत्र स्य इत्यस्य सकारः झल् तस्मात् होढः इति ढकारादेशः वढ स्य ति इति भवेत् तदा षढोः कहसि इति ढकारस्य स्थाने ककारादेशः भवेत् वक् स्य ति इति भवेत् षत्वम् आदेशप्रत्ययोः इति षत्वं भवेत् तस्मात् वक्ष्यति इति भवेत् वक्ष्यति वक्ष्यतः वक्ष्यन्ति एवं रूपाणि स्युः लृट् लकारे आत्मनेपदे वक्ष्यते वक्ष्येते वक्ष्यन्ते एवं रूपाणि स्युः लोट् लकारः वहतु वहतां वहन्तु एवं वहतु वहतात् वहतां वहन्तु एवं
एतां वहन्ताम् एवं रूपाणि स्युः। लकारे अवहत् अवहताम् अवहन्, आत्मनेपदे अवहत अवहेताम् अवहन्त एवं। विधिलिङ्गलकारः वहेत् वहेतां वहेयुः, आत्मनेपदे वहेत वहेयातां वहेरन्। आशीर्लिङ्गि परस्मैपदे संप्रसारणं भवेत् तस्य यासुट् आगमस्य कित्वात्, यथा यजधातौ इज्जात् इति कृतम् अस्माभिः, तथैव परस्मैपदे परे संप्रसारणं भवेत्, तस्मात् उह्यात् इति रूपं सिद्ध्यति। उह्यात् उह्यास्ताम् उह्यासुः इति, यथा इज्जात् इज्जास्ताम् इज्जासुः इति रूपं सिद्धं तथैव। आत्मनेपदे संप्रसारणं न स्यात्, तत्र यासुट् नास्ति, सियुट् वर्तते, तस्य कित्वं न विहितं, तस्मात् तत्र संप्रसारणं न स्यात्। तस्मात् वक्षीष्ट वक्षीयास्तां वक्षीरन् एवं रूपाणि स्युः। लुङ्लकारः, लुङ्लकारे कश्चिद् विषये सर्वं पूर्वम् अवगतमेव, किन्तु किं किं प्रयोक्तव्यम् इत्यत्र क्लेशः स्यात् कदाचित्। वह सिच् तकारः, तत्र इतश्च इति इकारस्य लोपः अभूत्। अस्ति सिचो पृक्ते इति ईडागमः, वह स ईत्। अधुना अत्र हकारः वर्तते, होढः इति ढकारादेशः, वढ स ईत्। ढकारस्य षढोः कहसि इति ककारादेशः, वक् सीत्। अडागमः न, अत्र न, एतस्मात् पूर्वं किं भवेत्, सकारः तत्र न, वदव्रज हलन्तस्याचः इति हलन्तलक्षणा वृद्धिर्भवेत्। वदव्रज हलन्तस्याचः इति हलन्तलक्षणा वृद्धिः भवेत्। पूर्वमेव भवेत्, एतस्मात् पूर्वमेव अत्रैव भवेत्। वाह वाह स ईत्, वदव्रज हलन्तस्याचः। अधुना होढः, वाढ स ईत्। षढोः कहसि, वाक् सीत्। अडागमः, अवाक् सीत्। मूर्धन्यादेशः, आदेशप्रत्ययोः, अवाक्षीत् अवाक्षीत् इति भवेत्। द्विवचने वह सिच् ताम् अस्ति, तस्थस्थमिपां तान्तन्तामः। ताम्, अत्र वह धातुः, हकारः झल् वा न वा? झल्, अयमपि झल्। झलो झलि इति सकारस्य लोपः स्यात्।
झलोझली झलोझली इति लोपः वह ताम झल वर्तते हकारस्य ढकारादेशः वढ ताम अधुना किं भवेत् झष् अयं झष् झषस्तथोर्धोधः तकारस्य धकारादेशो भवति वढ धाम इति भवेत् ष्टुत्वं ष्टुनाष्टुः वढ ढाम ढोढे लोपः व ढाम सहिवहो रोदवर्णस्य एवं कृत्वा अत्र न सारी वा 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 अत्र सर्वत्रापि आकारः अत्र वृद्धिः भवति यद्यपि सिचः लोपः अस्ति तथापि वृद्धिः स्यात् आकारः एव तिष्ठति सर्वत्र आकारः तत्र वदव्रजहलन्तस्य आचः इति सिज् लोपात् पूर्वमेव वृद्धिः करणीया वा ढाम् इत्यस्ति अधुना सहिवहो रोदवर्णस्य यद्यपि आकारः वर्तते तथापि ओकारादेशो भवति वो ढाम् अवोढाम् अडागमः अवोढाम् इति स्यात् अवाक्षीत् अवोढाम् अवाक्षुः उस् तत्र सिचः झलोझलीति सिचः लोपः नास्ति तस्मात् ढकारस्य ककारादेशः भवेत् अवाक्षुः इति भवेत् अवाक्षीः अवोढम् अवोढ अवाक्षम् अवाक्ष्वम् अवाक्षं किं भवेत् झल् नास्ति सकारस्य लोपः न स्यात् अवाक्ष्व इति स्यात् अवाक्ष्म अवाक्षम् अवाक्ष्व अवाक्ष्म एवं स्यात् आत्मनेपदं लुङि तत्र वृद्धिः नास्ति सिचि परस्मैपदेषु एव सिचि वृद्धिर्भवति तत्र अवः सकारः तकारः झलोझलीति सकारस्य लोपो भवेत् सकारः त आत्मनेपदं झलोझलीति लोपः वह त अत्र ढकारः वढ झषस्तथोर्धोधः वढ ध ष्टुत्वं वढ ढ लोपः सहिवहो रोदवर्णस्य इति वोढ इति भवेत् अवोढ अवोढ आतां तत्र अवक्षाताम् इति भवेत् तत्र झलोझली लोपः नास्ति अवोढ अवक्षाताम् अवोढ अवक्षातां किं स्यात् अवक्षाताम् अवक्षत आत्मनेपदेष्वनतः इति अत् आदेशो भवति अवोढ अवक्षाताम् अवक्षत
अवोढाः अवक्षाथाम् अवोढ्वम् इति स्यात्। तत्रापि ध्वं तत्र अवोढ्वम् इति भवेत्। धकारः वर्तते ध्वम् इत्यत्र, किन्तु होढः इति ढकारः, ढकारादुपरि धकारः वर्तते। ष्टुनाष्टुः इति धकारस्य ढकारादेशः, तदा पूर्वस्य ढकारस्य लोपः, स हि वहोरोदवर्णस्य इति अवोढ्वम् इति स्यात्। अवक्षि अवक्ष्वहि अवक्ष्महि एवं लुङ् रूपाणि। लृङ्लकारे अवक्ष्यत् अवक्ष्यताम् अवक्ष्यन् इति परस्मैपदेषु, आत्मनेपदेषु अवक्ष्यत अवक्ष्येताम् अवक्ष्यन्त एवम् इति ध्वादिगणः समाप्तः। इतः परम् अदादिगणः। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्।